अस्माभिः कृतः। सम्यक् अस्ति। गुरुदेव सादरं प्रणमामि। प्रणमामि महोदय। बहु सुन्दरं सुन्दरम् आयोजनं क्रियते भवद्भिः। एवमेव मध्ये मध्ये एतादृशमेव आयोजनं क्रियताम्, येन अस्माकमपि उत्साहवर्धनं भवेत्, अस्माकं विद्याशाखा इतोपि प्रसरेत्, अन्येपि छात्राः संस्कृतभाषकाः भवेयुः। या इह अस्माकं गुरुचरणैः कृता आसीत् सा एव इदानीं सम्पूर्णतां याति। भवत्सदृशाः तत्र संस्कृतसमुपासकाः सन्ति, ये संस्कृतं निरन्तरं संस्कृतगङ्गायाः धारा निर्वाहगत्या प्रवाहितुं समर्थाः भवन्ति, प्रवाहयन्ति च इति दृष्ट्वा मोदते मन्मनः। अस्माकं मनः, अस्माकं समेषां तत्र संस्कृतानुरागिणां मनः मोदते। पुनः अद्यतनीयं यत्किमपि वर्तते, मम तु कथनं बहु चलिष्यति, यत्किमपि वर्तते तत् साध्यताम्। जी, अत्र अस्माकं संस्कृत हजारीबाग तत्र संस्कृतभारती संस्था वर्तते महोदय। गौरवमहोदयाः सन्ति, एते चतुर्थं सत्रे पठन्ति, किन्तु संस्कृतभारत्याम् अपि एते पाठयन्ति। एते अपि अस्माकं अत्र कक्षायाः ते प्रशिक्षकरूपेण सन्ति। तर्हि अद्य मञ्चसञ्चालनं ते एव कारयन्ति। गौरवमहोदय। धन्यवादः। सर्वेभ्यो नमो नमः। अद्यतनीयायाम् आयोज्यमानायां संस्कृतगीतस्तुते काव्य इति प्रतियोगितायाम् अस्मिन् आमुखपटले भवतां समेषां स्वागतम् अभिनन्दनं च विदधामि। या अस्माकं परम्परा वर्तते तामेव अनुसृत्य अहं मङ्गलाचरणं कर्तुं कोमल भगिनीम् आकारयामि, यत् तत्र आगत्य मङ्गलाचरणं करोतु इति। सर्वेभ्यः नमो नमः। सानन्दमानन्द वने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथ मनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथं शरणं प्रपद्ये। आशाशुराशि भवदङ्गवल्ली भाषिदाशि कृतदोग्धसिन्धुं मन्दस्मृतिनिन्दृतसारदेन्दुं वन्दे रविन्दासं सुन्दरितों वन्दे रविन्दासं सुन्दरितों। धन्यवाद। शोभनं। बहु शोभनम्। एतदनन्तरं तत्र समागतानाम् अतिथीनां परिचयं कारयन् अहं गौरवम् अनुभवामि। तत्र अस्माकं कार्यक्रमे मुख्यातिथिरूपेण समागतवन्तः सन्ति डॉक्टर पंकज झा गुरुमहोदयाः। एते महोदयाः उत्तराखण्ड सर्वकारेण सम्मानिताः सन्ति, तथा च नव्यवैयाकरणाः अपि एते महोदयाः सन्ति। महोदयेन बहूनि संस्कृतगीतानि अपि गीतानि सन्ति। महोदयेभ्यः अस्मिन् कार्यक्रमे स्वागतम् अभिनन्दनं च विदधामि। सममेव अस्माकं तत्र अतिथिरूपेण एव सन्ति अस्माकं सहयोगिनः डॉक्टर मनीष चंद्र पांडे महाभागाः। महोदयेभ्यः अपि अस्मिन् कार्यक्रमे स्वागतम् अभिनन्दनं च विदधामि। तथा च अस्मिन् कार्यक्रमे उपस्थिताः सन्ति डॉक्टर राम सेवक महाभागाः, अस्माकम् अग्रजाः। महोदयेभ्यः अपि अस्मिन्
प्रतियोगितायाम् अस्मिन् कार्यक्रमे स्वागतम् अभिनन्दनं च करोमि। अत्र समागतानाम् अतिथीनां स्वागतगीतेन स्वागतं कर्तुम् अहं सीजल मिश्राम् आकारयामि यत् अत्र आगत्य स्वागतगीतं प्रस्तुतु इति। गौरव जी, कमपि एकं जनं वा तत्र जी महोदय। छात्रां वा एवं तत्र निर्दिशन्तु यत् ते सर्वं लिखेयुः। कः कस्मिन् क्षणे आगतः, कः किं कृतवान्, एतत् सर्वं वृत्तलेखनं यद् भवति न, इदानीं यदि लेखिष्यति तो पश्चात् पुनः वीडियो दर्शनार्थं कालः न अपेक्षते। अन्यथा किं भवति, कार्यक्रमः अतीतः भवति, तदा पुनः वीडियो जनाः तत्र पश्यन्ति, पुनः तत्सर्वं लिखन्ति। तो इदानीमेव यथा क्रमं ते सर्वे लिखेयुः, पश्चात् एकं वृत्तं निर्माय मह्यं प्रददातु, अहं संस्कृतसंवादे प्रेषयिष्यामि। अस्तु, आम् मध्ये मध्ये चित्राकर्षणमपि कुर्वन्तु। किं महोदय ध्वनिः न आगतः। अत्र साधना वर्तते गौरवजी, साधना। आं महोदय। स्नेहा सिंह। हाँ महोदय, सर्वेभ्यः नमो नमः। हाँ, नमो नमः। साधना, अत्र किं किं भवति कविसम्मेलने तत्सर्वं भवती लिखतु। सम्यक् अस्ति? कः मनसञ्चालनं करोति, के अत्र मुख्यातिथिरूपेण विराजमानाः सन्ति, एतत् सर्वं किं किं भवति सर्वं लिखतु भवती। सम्यक् अस्ति भो? चलतु गौरवजी। अग्रे चलामः। तर्हि स्वागतगीतं प्रस्तुतुं सृजल सचित्रेण आगच्छतु। महोदय ग्रुप में लिख के डालना है। नहीं नहीं, आप अपने पास कागज में लिख के रखो। सर्वेभ्यो नमो नमः। नमो नमः। प्रणति भवैर्व्याहराम स्वागतं शुभवन्दनं। प्रणति भवैर्व्याहराम स्वागतं शुभवन्दनं। शब्दपुष्पैराचिरामः श्रीमतामभिनन्दनं। प्रणति भवैर्व्याहराम स्वागतं शुभवन्दनं। प्रणति भवैर्व्याहराम स्वागतं शुभवन्दनम्। अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय। अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय। प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय। प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय। प्रणति भावै व्याहराम स्वागतं शुभवन्दनं। प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं। नयनदीपैर्वयं कुर्मो मतिमतां विराजनं। नयनदीपैर्वयं कुर्मो मतिमतां विराजनं। प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं। प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं। स्वागतं शुभवन्दनं। स्वागतं शुभवन्दनं। धन्यवाद। बहु शोभनं गीतं भवत्या गीतम्। एतस्मात् अनन्तरं यत् अस्माकं यत् कार्यक्रमः निर्धारितः अस्ति तस्मिन् एव वयं सर्वे गच्छामः, प्रविशामः। यथा वयं जानीमः एव यद् इयं प्रतियोगिता अस्माभिः आयोजिता वर्तते। 20 अङ्कानाम् इयं प्रतियोगिता वर्तते। सर्वे सज्जाः सन्ति। सर्वे स्वकीयं प्रस्तुतिम् अत्र कुर्वन्तु। सर्वादौ
अहं स्वकीयां प्रस्तुतिं प्रस्तुतुं साधना भगिनीम् आकारयामि स्वकीयां प्रस्तुतिं प्रस्तुयात् इति। धन्यवाद महोदय। मनीष महोदयः अत्र निर्णायकरूपेण तत्र सन्ति। मनीष महोदयः, गुरुजी। हाँ हाँ महोदय, वदामि। 20 अङ्कानाम् इयं प्रतियोगिता वर्तते। 10 अङ्काः भवद्भिः देयाः वर्तते, 10 अङ्काः रामसेवक महोदयेन अस्तु देयाः। तर्हि 20 अङ्कानां नामानि लिखित्वा महोदय। जातम्। अस्तु महोदय। साधना सचित्रम। ध्वनि सम्यक् रूपेण श्रूयते महोदय? श्रूयते श्रूयते। अधरं मधुरं वदनं मधुरं नयनं मधुरं हसितं मधुरं हृदयं मधुरं गमनं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरम् वचनं मधुरं चरितं मधुरं वसनं मधुरं वलितं मधुरं चलितं मधुरं भ्रमितं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरम् वेणुर्मधुरो रेणुर्मधुरः पाणिर्मधुरः पादौ मधुरौ नृत्यं मधुरं सख्यं मधुरं मधुराधिपतेरखिलं मधुरं गीतं मधुरं पीतं मधुरं भुक्तं मधुरं सुप्तं मधुरं रूपं मधुरं तिलकं मधुरं मधुराधिपतेरखिलं मधुरं कर्णं मधुरं तरणं मधुरं हरणं मधुरं भ्रमणं मधुरं वमितं मधुरं शमितं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरं गुञ्जा मधुरा माला मधुरा यमुना मधुरा वीची मधुरा सलितं मधुरं कमलं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरम् गोपी मधुरा लीला मधुरा युक्तं मधुरं भुक्तं मधुरं दृष्टं मधुरं श्रेष्ठं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरं गोपा मधुरा गावो मधुरा यष्टिर्मधुरा सृष्टिर्मधुरा दलितं मधुरं फलितं मधुरं मधुराधिपतेरखिलं
मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरं मधुराधिपतेरखिलं मधुरम्। धन्यवादः। बहु शोभनं। भवतीभिः गीतम्। एतस्मात् अनन्तरम् अस्ति पीयूष कुमारः। पीयूषम् अहं निवेदयामि यत् अत्र आगत्य स्वकीयं यदस्ति काव्यं तत् प्रस्तुतु इति। पीयूषः, भवतः अनम्यूट् क्रियताम्। नमो नमः सर्वेभ्यः। अद्य अहं प्रथमं संस्कृतस्य स्वस्य कविता प्रस्तोतुं गच्छामि। उच्यते यत् प्रेम्णः सर्वे समे भवन्ति, परन्तु कदाचित् द्वयोः हृदययोः मध्ये दूराणि केवलं दूरस्य विषये एव न भवन्ति। परिस्थित्याः ग्रामस्य नगरस्य च स्वप्नानां सत्यानां चापि भवन्ति। कदाचित् हृदयं कस्मैचित् एतावत् इच्छति यत् सः स्वयमेव अवगच्छति यत् कदाचित् एषः प्रेम तस्य भागे न लिखितमासीत्। इदं प्रेम एका भावना, तादृश प्रेमस्य कथा। अत्र मम काव्यं प्रेमस्य निगडाः इत्युक्ते प्रेम की बेड़ियां। तर्हि प्रारम्भं करोमि अहम्। अहं हिंदी माध्यमस्य लम्पटः अस्मि। अहं हिंदी माध्यमस्य लम्पटः अस्मि, त्वम् आङ्ग्ल माध्यमस्य उर्वशी प्रिये। अहं हिंदी माध्यमस्य लम्पटः अस्मि, त्वम् आङ्ग्ल माध्यमस्य उर्वशी प्रिये। अहं ग्रामस्य रजः मृत्तिका च, त्वं नगरस्य चकाचक्यं प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। त्वं प्रकृत्याः सुष्ठु कृतियसि, त्वं प्रकृत्याः सुष्ठु कृतियसि, अहमस्मि पृथिव्याः भारः प्रिये। त्वं नित्यं करोषि स्नानम्, अहमस्मि अमावस्यायाः चन्द्रमा प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। त्वं प्रयुज्यसे फेनकं नित्यम्, अहं लिम्पामि सर्षपतैलं प्रिये। त्वम् अय्यरस्य सङ्गिनी भविता असि, त्वम् अय्यरस्य सङ्गिनी भविता असि, अहमस्मि भाग्यहीनः जेठालालः प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। अहमस्मि काकस्य कटुवाणी, त्वं मयूर्या ध्वनि अमूल्या प्रिये। त्वं स्त्रियः आमानुषी ममता असि, अहं निर्दयः मांसाभक्षी प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। अहम् एकः दानस्य कम्बलम् अस्मि, त्वम् अस्ति और्णपट्टः प्रिये। अहं साधारणः मध्यमवर्गीयः अस्मि, त्वम् असि धनस्य डाकिनी प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। अहं धनस्य कृते कृपणः अस्मि, तव कुटुम्बं राजवल्लभं प्रिये। अहं दुर्भिक्षस्य वन्द्यां भूमिः, त्वं माघस्य आढकी असि प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। अहं चैत्रस्य अपरिपक्वः आम्रफलम् अस्मि, त्वं कल्मयाम्रः ज्येष्ठमासस्य प्रिये। त्वं फाल्गुनस्य बहुमूल्यः कण्टकी फलम्, अहम् अस्मि चूर्णस्य अल्पार्घ्रः प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। त्वं स्वगृहस्य भार्गवी असि, त्वं स्वगृहस्य भार्गवी असि, अहम् अनाहूतः अतिथिः प्रिये। त्वं स्वगृहस्य सुवासिनी असि, अहं योतकस्य विनिमयः सम्भारः प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। त्वं बहुमुक्तचित्ता असि, अहं रूढिवादस्य दासः प्रिये। त्वं राज्ञी स्वस्य वीथीनाम्, अहमस्मि क्षेत्रस्य पिशाचः प्रिये। कथं भविष्यति अस्माकं मेलनं प्रिये, कथं भविष्यति अस्माकं मेलनं प्रिये। एतावत् श्रुत्वापि न परिवर्तितः भवत्या किमपि निर्णयः प्रिये। तर्हि क्षमायाचेन केवलं वदिष्यामि, न भविष्यति अस्माकं मेलनं प्रिये, न भविष्यति अस्माकं मेलनं प्रिये।
प्रेम सर्वदा संयोगस्य कथा न भवति, कदाचित् प्रेम्णः अपि त्यागः इति अर्थः। धन्यवादः। शोभनम् शोभनमस्ति। गुरुमहोदयः किमपि अग्रे चलामः। अस्य विषये वक्तुम् इच्छन्ति किम्? अस्याः कवितायाः विषये आम्, आम्। किमपि? एकमेव प्रतिभा तु अतीव प्रखरा वर्तते। इदानीं पूर्वं छन्दसि रचयन्तु। छन्दमुक्तानि या छन्दमुक्तस्वरूपाः कविताः इदानीं संस्कृते न प्रविष्टाः। ते न प्रवेशेयुः इत्येवम् अस्माकम् इच्छा। यतोहि किमपि उक्त्वा किमपि लिखित्वा जनाः कवयः भवन्ति, परन्तु कविभवने कीदृशी प्रतिभा अपेक्षते, कीदृशी तत्र बुद्धिः अपेक्षते, अथ च कीदृशः परिश्रमः अपेक्षते, एतत् सर्वमपि छन्दशास्त्रं पठित्वा एव वयं जानीमः। एतस्मात् पूर्वं छन्दसि अपि रचयन्तु। मुक्ताः कविताः अपि अग्रे आगमिष्यन्ति, परन्तु यावत्पर्यन्तं संस्कृतसमाजे एतस्य प्रतीक्षा वर्तते तावत्पर्यन्तं वयमपि प्रतीक्षमाणाः भवामः। यदा आगमिष्यति तदा अस्माकमपि आगमिष्यति। एतदेव। इदानीम् अग्रे चल्यताम्। आम् महोदय, धन्यवादः महोदय। अग्रिमा अस्ति निशा पाण्डे। निशा भगिनी अहं विनिवेदयामि यत् अत्र आगत्य यदस्ति प्रस्तुतिं प्रस्तौतु इति। सर्वेभ्यः नमो नमः। नमो अद्य अहम् एकं श्लोकं वदामि। द्वादशज्योतिर्लिङ्गाष्टकं स्तोत्रम्। सौराष्ट्रदेशे विसदेति रम्ये ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावतीनं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधातिसङ्गे तुलाद्रितुङ्गे अपि मुदावतंसं भक्तिप्रदानाय कृपावतीनं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। अवन्तिकाया विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकालमहासुरेशम्। वन्दे महाकालमहासुरेशं। कावेरिकानर्मदयोपवेत्रे समागमेशाजनितायनाय सदेव माधा त्रिपुरे वसन्तं मोङ्कारमीशं शिवमेकमीडे। पूर्वोत्तरस्वनिकानिधाने सदा वसन्तं गिरिजासमेतं शुराशुराराधितपादपद्मं श्रीवैद्यनाथं तमहं नमामि। यामेशदङ्गे नगरे तिरम्मे विभूषिताङ्गं विवेश भोगे सद्फलमुक्ति प्रदमेशकं श्रीनागनाथं शरणं प्रपद्ये। महाद्विपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनित्रे सुराशुरीर्यक्षमुहोरकात्ते केदार
शिवमेकमीडे सैलवसन्तं गोदावरीतीरपवित्रदेशे यद् दर्शनात्पातकमाशुनाशं प्रियातितं त्र्यम्बकमीशमीडे प्रियातितं त्र्यम्बकमीशमीडे सुताम्रपाणिर्जलराशियोगे निपत्य सेतुं विशिखैरसङ्ख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यां नियतं नमामि यं डाकिनी शाकिनीकासमाजे निषेव्यमानं विसिताश्च नैश्च सदैव भीमादिपत्प्रसिद्धं तं शङ्करं भक्तहितं नमामि सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये इलापुरी रम्यविशालकेऽस्मिन् शमुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरस्वभावं ग्रीष्णेश्वराख्यां शरणं प्रपद्ये ग्रीष्णेश्वराख्यां शरणं प्रपद्ये ज्योतिर्मया द्वादशलिङ्गकानां शिवात्मनं प्रोक्तेदं क्रमेण स्तोत्रं पठित्वा मनुज्योतिभक्त्या फलं तदालोक्य निजं भजेच्च फलं तदालोक्य निजं भजेच्च इति श्रीद्वादशज्योतिर्लिङ्गाष्टकं स्तोत्रं सम्पूर्णम्। बहुशोभनम्। अग्रे चलामः। अग्रिमा वर्तते शिवानी मेहता। शिवानी मेहताम् अहं निवेदयामि यत् श्लोकं यदस्ति तत्र आगत्य श्रावयतु इति। शिवानी मेहता। सर्वेभ्यो नमो नमः महोदय। नमो नमः। अहं नाम शिवानी कुमारी अस्ति। अहम् एकं श्लोकं गास्यामि। कश्चित् कान्ता विरह गुरुना स्वाधिकारात् प्रमता सापनास्तङ्गमित महिमा वसभोगेन भर्तु यक्षचक्रे जनकतनया स्नान पुण्योदकेषु स्निग्धछायातरसु वसतिं रामगिर्याश्रमेषु। धन्यवाद। इतोपि एकमस्ति न? कथं धन्यवादः? कथम् इतोपि एकमस्ति न? शिवानी किरातार्जुनीयस्य किं श्लोकं वर्तते? गायतु महोदय। एक और मतलब कि मेघदूतम का श्लोक गाते हैं उत्तर में का। विद्युत्वन्तं ललितवनिता सेन्द्रचापं सचित्रा संगीताया प्रहतमुर्जा स्निग्धगम्भीरघोषम् अन्तस्तोऽयं मणिमय भुवस्तु गम आम्रालि
ठीक है सम्यक्। अग्रे चलामः। अत्र अस्माभिः दृश्यते डॉक्टर सुनील महोदयाः भवताम् अस्मिन् कार्यक्रमे स्वागतमस्ति। जी नमो नमः। अग्रे चलामः। सुनील महोदय नमो नमः। चलतु। अग्रिमा अस्ति ज्योत्सना माही। ज्योत्सना भगिनी अहम् आकारयामि यद् श्रीकृष्णाष्टकम् अत्र आगत्य प्रस्तुतवती। ज्योत्सना माही। नमो नमः महोदय। नमो नमः। भजे प्रजैकमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपुच्छगुच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरम् मनोजगर्वमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं करारविन्दकोधरं स्वतावलोकसुन्दरं महेन्द्रमनदारणं नमामि कृष्णवारणम् कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं जाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं यशोदयोसुभूतयोसुगोपयोसनन्दयो युतं सुखैकदायकं नमामि गोपनायकम् सदैव पादपङ्कजं मदीयमानसे निजं दधानमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसम् भुवो भरावतारकं भवाब्धिकर्णधारकं यशोमतीकिशोरकं नमामि चित्तचोरकं दृगन्तकान्तभङ्गिनं सदा सदा नसङ्गिनं विनेतिने नवं नमामि नन्दसम्भवम् गुणाकरं सुखाकरं कृपापरं सुरद्विषन्निकन्दनं नमामि गोपनन्दनं नवीनगोपनाकरं नवीनकेलिलम्पटं नमामि मेघसुन्दरं तडित्प्रभानसत्पटम् समस्तगोपनन्दनं हृदम्बुजैकमोदनं नमामि कुञ्जमध्यगं प्रसन्नभानुशोभनं निकामकामदायकं दिगन्तचारुसायकं रसालवेणुगायकं नमामि कुञ्जनायकम् विदग्धगोपिकामनोमनोख्यतल्पशायिनं नमामि कुञ्जकानने प्रवृद्धवह्निपायिनं किशोरकान्तिरञ्जितं त्रिकञ्चनं सुशोभितं गजेन्द्रमोक्षकारिणं नमामि श्रीविहारिणम् यदा तदा यथा तथा तथैव कृष्णसत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं च पत्यधित्ययः पुमान् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान्। धन्यवाद महोदय। बहु शोभनम्। इयं प्रस्तुतिः वर्तते। सर्वे प्रतिभागिनः अत्र ध्यानं दद्युः। सर्वे समयस्य उपरि अपि ध्यानं दद्युः। यत् समयः निर्धारितः अस्ति तस्मिन् उपरि अपि अस्माभिः अवधानं दातव्यं वर्तते। अग्रे चलामः। महोदय, अत्र अस्यां प्रतियोगितायां ये छात्राः आगच्छन्ति ते किं स्मृत्वा गीतं श्रावयिष्यन्ति वा दृष्ट्वा गीतं श्रावयिष्यन्ति? महोदय, केचन तु दृष्ट्वा एव श्रावयन्तः सन्ति।
अस्तु। दृष्ट्वा दृष्ट्वापि भवतु महोदय, यतोहि अस्माकं प्रथमा या प्रतियोगिता अस्ति अस्माभिः आयोजिता, अतएव दृष्ट्वा एव वदेयुः। तस्य उपरि अपि अत्र अङ्कानि देयानि वर्तन्ते न? ये तु स्मृत्वा गीतं श्रावयिष्यन्ति, ये तु मन्ये श्रेष्ठाः सन्ति। हाँ तत् चर्चा कुर्मः, वयं महोदय। चर्चां कुर्मः। रामसेवक महोदयः किमपि वदन् अस्ति। मनीष महोदय, आम् अनन्तरम् अस्य विषये चर्चां कुर्मः, है न? अस्तु। तावत् अत्र सविता मिश्रा भगिनी वर्तते। सविता मिश्रा भगिनी नमो नमः। सीजल अस्ति। हाँ सीजल एव अस्ति। चलो सृजन अस्तु आह्वयतु। हाँ तर्हि भवन्तः लिखन्तु अपि यत् नामस्ति। अस्तु अग्रे सीजल मिश्राम् अहम् आकारयामि यद् श्री पार्वती वल्लभ स्तोत्रं प्रस्तुतुं इच्छतु। सर्वेभ्यो नमो नमः। हाँ नमो नमः सृजन। मेरी आवाज जा रही है? हरिओम। जी जी। नमो भूतनाथं नमो देवदेवं नमः कालकालं नमो दिव्यतेजं। नमो भूतनाथं नमो देवदेवं नमः कालकालं नमो दिव्यतेजं। नमः कामभस्मं नमः शान्तशीलं भजे पार्वती वल्लभं नीलकण्ठं। भजे पार्वती वल्लभं नीलकण्ठं। सदा भक्तराक्षं सदा सैव पूज्यं सदा शुभ्रभस्मं। सदा तीर्थं रक्षं सदा सैव पूज्यं सदा शुभ्रभस्मं। सदा ध्यानयुक्तं सदा ज्ञानतल्पं भजे पार्वती वल्लभं नीलकण्ठं। भजे पार्वती वल्लभं नीलकण्ठं। श्मशानं शयानं महास्थानवासं शरीरं गजानां सदा चर्मवेष्टम्। श्मशानं शयानं महास्थानवासं शरीरं गजानां सदा चर्मवेष्टम्। पिशाचं निशोचं प्रशूनां प्रतिष्ठं भजे पार्वती वल्लभं नीलकण्ठं। भजे पार्वती वल्लभं नीलकण्ठं। फणिनागकण्ठे भुजङ्गाध्यनेकं गलेरुण्डमालं महावीरसूरम्। फणिनागकण्ठे भुजङ्गाध्यनेकं गलेरुण्डमालं महावीरशूरम्। कटे व्याघ्रचर्मं चिदाम्भस्मलेपं भजे पार्वती वल्लभं नीलकण्ठं। भजे पार्वती वल्लभं नीलकण्ठम्। उदाशं सुदाशं सुकैलासवासं धरानिर्धरं निर्विकल्पं निरीहम्। उदासं सुदासं सुकैलासवासं धरानिर्धरं संस्थितं हृदयदेवम्। अजाहेमकल्पं द्रुमं कल्पसे
मुनीनां वरेण्यं गुणारूपवर्णं द्विजैषं पठन्तं सेवं वेदशास्त्रम् मुनीनां वरेण्यं गुणारूपवर्णं द्विजैषं पठन्तं सेवं वेदशास्त्रम् अहो दीनवत्सं कृपालं महेशं भजे पार्वती वल्लभं नीलकण्ठम् भजे पार्वती वल्लभं नीलकण्ठं भजे पार्वती वल्लभं नीलकण्ठं भजे पार्वती वल्लभं नीलकण्ठम्। धन्यवाद। बहु सुगुणा प्रस्तुतिः। गौरव महोदय, आं महोदय, अत्र अस्माकं गुरुमहोदयाः उपस्थिताः सन्ति। एते सुगायकाः है न, एवं सुकवयः अपि सन्ति। निश्चयेन। तर्हि कथं न एतेषां गुरुवर्याणाम् एकं गीतं शृणुमः, अनन्तरं छात्राणां गुरुमहोदयः किं गुरुमहोदयस्य एकं सुप्रसिद्धं गीतं वर्तते, अहं समूहे प्रेषितवान्। शनै शनै मम जीवने आगच्छ। हाँ, तर्हि महोदयानां विनिवेदयामि। कति जनाः अवशिष्टाः? चत्वारः जनाः अवशिष्टाः वर्तन्ते। इत्युक्ते मन्ये अर्धघण्टा इतोपि लगिष्यन्ति एव। सर्वे सुकण्ठाः सन्ति, सर्वे ससुराः सन्ति। अहं तु असुरः, सुरः नास्ति। तथापि असुरकण्ठेन किमपि श्रावयितुं प्रयते, यतोहि इदानीं पर्यन्तं येन केनापि श्रावितं, यया कयापि श्रावितं वा अतीव शोभनं। प्रस्तुतिः अतीव तत्र किं सन्तोषप्रदा वर्तते। आगामिनि काले एतेषां प्रयोगः यदि एते स्वयमेव किमपि रचयेयुः तु अतीव लाभाय अस्माकं कृते भविष्यति, संस्कृतसमाजाय लाभाय भविष्यति इति अहं मन्ये। अस्तु, तु तमेव गीतं श्रावयामि। पुनः कुत्रचित् गमनमपि अस्ति, तु यावत्पर्यन्तं स्थातुं तत्र प्रभवामि तावत्पर्यन्तम् अहं स्थास्यामि। चलतु, तावत् तदेव गीतं भवतां पृष्ठात्। प्रतिफलं मम संस्मरणं स्मरणे मात्रं त्वं हृदयस्य मां वार्तां कथयान्यहं कम्। प्रतिफलं मम संस्मरणं स्मरणे मात्रं त्वं हृदयस्य मां वार्तां कथयान्यहं कम्। तव मम तव एक प्राणः किं कुर्याम्। भ्रमाणि नित्यानि गायानि लेखानि तव कृते किं कुर्याम्। शनैः शनैः मम जीवने आगच्छ, शनैः शनैः मम हृदयं चोरय। त्वत्तः प्रेम गति में शुभ्रे प्रियतमे, सती मेलने जानीहि, सती मेलने जानीहि ज्ञापने। साम वही तेरे बिना सनम, सायं हि तत् कार्यं हि तत् पाम बिना सुहृदे। नींद नहीं चैन नहीं तेरे बिना सनम, निद्रा नहीं त्वरामो नहीं पाम बिना सुप्रिये। तव मम तव एक प्राणः किं कुर्याम्। भ्रमाणि नित्यानि गायानि लेखानि तव कृते किं कुर्याम्। शनैः शनैः मम जीवने आगच्छ, शनैः शनैः मम हृदयं चोरय। त्वत्तः प्रेम गति में शुभ्रे प्रियतमे, सती मेलने जानीहि ज्ञापने। संस्कृतात् संस्कृतज्ञेया, संस्कृते सकला कला, संस्कृते सकलम ज्ञानम, संस्कृते किं न वर्तते। संस्कृत से संस्कृति को जानना चाहिए। संस्कृत में संपूर्ण कला का भंडार विद्यमान है।
संस्कृते सकलम ज्ञानम, संपूर्ण ज्ञान संस्कृत में विद्यमान है। ऐसा क्या है जो संस्कृत में नहीं है? यदि सब कुछ संस्कृत में है तो रैप कहाँ जाएगा? रैप ही तो संस्कृत में नहीं आएगा। आनंद लेते हैं रैप का इन संस्कृत। तव योग जीवने सुसंयोग श्रावयामि तमहं तु सर्वान् त्वं मत्तः दूरेऽहम् एकाकी सतीरे प्रार्थये सदा परमेशान् त्वां विना दिनं मम गतमेकवर्षं मम भवतु दशा स्थितिं त्वां सर्वां ममपि ज्ञापय प्रत्यवर्तय कदापि त्वं मम पात्रये नु सहेऽहं किल खेद्येऽहं त्वां विना सुजने ताप्य सर्वं गतं मे त्वां विना सुप्रिये शयेऽहं किल खेद्येऽहं त्वां विना सुहृदे प्राप्य सर्वं गतं मे तां विना सुरमे तव मम तव एक प्राणः किं कुर्याम् भ्रमणेत्यानि गायानि लेखानि तव कृत किं कुर्याम् शनैः मम जीवने आगच्छ शनैः मम हृदयं चोरय त्वत्तः प्रेम कति मे शुभ्रे प्रियता मे सती मेलने जानीहि ज्ञापने हो सती मेलने जानीहि ज्ञापने आहा सती मेलने जानीहि ज्ञापने सती मेलने जानीहि ज्ञापने। धन्यवादः। संस्कृताय किमपि संस्कृते नवीनतया भाव्यम् इति धिया एतादृशं किमपि लिखामि रचयामि भवतां समेषां सुहृज्जनानां शुभकामनां प्राप्नोमि। इत्येवं क्रमेण संस्कृतस्य कृते यत्किञ्चित् कर्तुम् अर्हामि तत् करोमि। भवतां समेषाम् एतादृशीं गोष्ठीं दृष्ट्वा अतीव मोदे हर्षामि च। इदानीम् अग्रे भवन्तः चालयन्तु। अहं यावत्पर्यन्तं स्थातुम् अर्हामि तावत्पर्यन्तम् अत्रैव स्थास्यामि। धन्यवादः। धन्यवादः आचार्याः। भवतां गुरुवर्याणाम् अत्र उपस्थितिः तु अस्माकं कृते महती वर्तते। तथापि अत्र गुरुमहोदयेन यत् गीतं यत् गानं यत् चलचित्रगानं गीतं तत्तु बहु शोभनं बहु हृदयाह्लादकम् अत्र उपस्थितानां सर्वेषां छात्राणां कृते अस्माकं कृतेपि वर्तते एव। अस्माकं अत्र वयं सर्वे छात्राः अस्य गीतस्य कृते हार्दिकम् अभिनन्दनं कुर्मः। महोदय धन्यवादः। पुनः एकवारं मम पक्षतः अपि धन्यवादः गुरुमहोदयः। अस्माकं सौभाग्यम् अस्ति यद् अहं भवतां श्रीमतां सम्पर्के अस्मि इति अस्माकं सौभाग्यं वर्तते। अस्माकमपि सौभाग्यं वर्तते यद् अद्य आरभ्य अहमपि अस्मि। धन्यवादः आचार्याः। अत्र ये छात्राः सन्ति ते जानन्तु अत्र ये गुरुमहोदयाः सन्ति ते केवलं गीतम् एव न गायन्ति अपि तु हिंदी भाषायां संस्कृत भाषायाम् उभयविधमपि गीतं रचितुम् अपि पारङ्गताः सन्ति। यत्र कुत्र विशिष्ट संगोष्ठौ अपि गच्छन्ति तत्र संस्कृत प्रचाराय प्रसाराय इमे दत्तचित्ताः सन्ति। अस्माकं प्रेरकाः अस्माकम् अग्रजाः ज्येष्ठाः सन्ति। तथा च अत्र अस्माकं परमपूज्याः वासुदेव द्विवेदी गुरुवर्याणां लिखितं यत् किमपि गीतं पुस्तकं संस्कृत संवर्धनाय वर्तते तं गीतं तं रचितं यत् किमपि अस्ति पुस्तकं तानि सर्वाणि कार्याणि कर्तुं गुरुवर्याः अग्रे आगच्छन्ति। अस्माकं प्रेरकाः सन्ति। अतः एतेषां गुरुवर्याणाम् अत्र उपस्थितिः अस्माकं कृते बहु महनीया वर्तते, गौरवान्विताः वर्तते। धन्यवादः महोदय। गुरुजी अग्रे चलामः। प्रणमामि गुरुमहोदय। महोदय अग्रे
अग्रिमा अस्ति प्रीतिकुमारी। अहं ताम् आकारयामि यत् अत्र आगत्य यत् प्रस्तुतिः अस्ति तं प्रस्तुयात्। नमो नमः। अहं प्रीति अस्मि। अहं किरातार्जुनीयस्य श्लोकं गायामि। श्रेयः कुरूणाम् अधिपस्य पालनीं प्रजासु वृत्तिं यमयुङ्क्त वेदितुम् सवर्णलिङ्गे विदितस्य समाययो युधिष्ठिरं द्वैतवने वने चरः ऋतप्रणामस्य महीभुजे जितां सपत्नेन निवेदयिष्यतः न विव्यथेतस्य मनो न हि प्रियं प्रवक्तुमिच्छन्ति मृषाहितैषिणा प्रियासु युक्तैर्विपचारचक्षुषो न वञ्चनीया प्रभो अनुजीविभिः अतोऽर्हसि छन्तुं साधु साधु वा हितं मनोहारि च दुर्लभं वच शकिं सखा साधु न शासति योधिपम् हितान्यसं शृणोति सखिं प्रभु सदानुकूलेषु हि कुर्वते रतिं नृपेष्वमातेषु च सर्वसम्पदा। धन्यवाद। अग्रे अस्मिन् एव क्रमे अस्ति अंजलि भगिनी। ताम् अहम् आकारयामि यत् या प्रस्तुतिः वर्तते तां प्रस्तुतिं प्रस्तुतु इति। अंजलि। आम् महोदय, परं तिष्ठन्ति। सर्वेभ्यो नमो नमः। मम नाम अंजलि। अद्य संस्कृतकविसम्मेलनं। भवती कुत्र अस्ति? अंजलि। तर्हि अहं मन्दाचान्ता छन्द सर्वप्रथमं वदामि। भवत्याः चित्रं न दृश्यते। चित्रं न दृश्यते। देव्या सकरकलितैः ध्वनि न श्रूयते। हरि ओम्। म्यूट् वर्तते। मेरी आवाज जा रही है गुरुजी? अंजलि, अंजलि। हाँ गुरुजी। आपको सचित्र उपस्थित होना है। तो चित्र दिख नहीं रहा था क्या? नहीं। अब? हाँ ठीक है। अद्य हम मन्दाक्रान्ता छन्द सर्वप्रथमं वदामि। सीता देव्या सकरकलितैः सल्लकी पल्लवाग्रैः अग्रे लोलाः कलभको याः पुरा वर्धितो भूत् वर्ध्वसाधं पयसि विहिरन् दर्पात् उद्यमेन द्वैरादपतिना सन्निपात्याभियुक्तः उद्यमेन
द्वैरादपातेना सन्निपात्याभियोक्तः अथ शिखरणी छन्द अहं वदामि। इदं विश्वं विदेवदभियुक्तेन मनसा प्रियासोकोजेयं कुसुममिव घरमोऽध्यापयते स्वयं चेतात्यागम् विलिपन विनोद्याप्यशुलभः तदाद्याप्योच्छ्वासो भवति ननु लाभो निरुदितम् तदाद्याप्योच्छ्वासो भवति ननु लाभो निरुदितम्। यदि गुरुजी आपकी इच्छा हो तो मैं एक गीत गाऊं। इच्छा तु अस्ति, किन्तु गौरवमहोदया वदिष्यति किं भविष्यति? वदिष्यामि। अनन्तरम् अस्ति न प्रतियोगिता इयं प्रचाल्यमाना वर्तते, तो अस्यां प्रतियोगितायाम् एकमेव भवतु। अनन्तरं यदा महोदयाः अङ्कान् दास्यन्ति अनन्तरं यदि समयः अवशिष्टः भविष्यति तर्हि निश्चयेन गीतमपि भविष्यति। यदि अन्यः कोऽपि एष्यति तर्हि तस्यापि भविष्यति। अग्रे चलामः। अस्तु महोदय, धन्यवाद। अग्रे चलामः। अग्रिमा वर्तते चान्दनी भगिनी कृष्णगीतम् इति अस्ति। चान्दनी भगिनी अहम् आकारयामि, आगत्य गीतं प्रस्तुतु। सर्वेभ्यो नमो नमः। भज रे मानव मूड मनोहर नेकम नाम रे, कृष्ण कृष्ण घनश्याम रे नाम। भज रे मानव मूड मनोहर नेकम नाम रे, कृष्ण कृष्ण घनश्याम रे नाम। एतत् नाम परम रमणीयं ऋषि मुनि देव तनुज वरणीयम्। एतत् नाम परम रमणीयं ऋषि मुनि देव मनसा सदा सखी स्मरणीयं कलिमल धाम रे, कृष्ण कृष्ण घनश्याम रे नाम। एतत् कृष्ण नाम नवनीतं मधुरं येन कदापि न पीतम्। एतत् कृष्ण नाम नवनीतं मधुरं येन कदापि न पीतम्। तेन वृथ जनं खलु नित्यं मङ्गलधाम रे, कृष्ण कृष्ण घनश्याम रे नाम। भज रे मानव मूड मनोहर नेकम नाम रे, कृष्ण कृष्ण घनश्याम रे नाम। कृष्ण कृष्ण घनश्याम रे नाम। धन्यवाद। अग्रे अंकिता अस्ति। अंकिता न दृश्यते। महोदय, अत्र तु समेषां प्रतिभागिनां तु मन्ये जातमेव। नहीं, कोमल वर्तते। तथापि कोमल वर्तते। कोमल। अच्छा, एवं कोमल अस्ति। तर्हि अत्र अस्ति। हाँ, कोमल अस्ति। हाँ, क्षम्यतां। तर्हि कोमल भगिनी यद् प्रस्तुतिः या वर्तते तां प्रस्तुतिं प्रस्तुतु। जीवने तु भवतु संस्कृतं
चिन्तनेऽपि भवतु संस्कृतं जीवने तु भवतु संस्कृतं चिन्तनेऽपि भवतु संस्कृतं कृपया ईश्वर भारत्या सर्वत्र भवतु संस्कृतं संस्कृतं वदन्तु सदा संस्कृतं लिखन्तु सदा सम्यक्तया पुरुषापि संस्कृतं पठन्तु सदा संस्कृतं शृण्वन्तु सदा संस्कृतं जानन्तु सदा सर्वजनेशः आनन्देन संस्कृतं ब्रुवन्तु सदा भूरि पठामः भूरि लिखामः भूरि श्रूयामः भूरि गायामः जीवने तु भवतु संस्कृतं चिन्तनेऽपि भवतु संस्कृतं संस्कृतगङ्गा प्रवहति सदा देवपि संस्कृतं कथयति सदा देशविदेशे समस्तराष्ट्रे संस्कृतभाषा गूंजति सदा जीवने तु भवतु संस्कृतं चिन्तनेऽपि भवतु संस्कृतं हो गया। अस्तु बहु सुन्दरं शोभना एकं कथयितुम् इच्छामि। एतत् गीतं केन रचितं? न महोदय अस्य रचनाकारः कः? कोमल जी कोमल, इस गीत को किसने लिखा है, जानती हो क्या? न जानाति। एतत् गीतं मदीय शिष्येण रचितं। श्री अमित सिंह झा। अमित कुमार झा इदानीं दरभंगा मध्ये पाठयन् वर्तते। तेनैव रचितं। यदा सः प्रयाग मध्ये सर्वज्ञभूषण महोदयेन साकं संस्कृतगंगा भवने तत्र वसति स्म, तदा आं महोदय जानामि। जी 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 सः मदीयः प्रियः वर्तते। तेन उक्तं यत् गुरुजी एकं रचयितुम् इच्छामि, किं तत्र कः भावः भवेत्, कीदृशं भवेत्, एतत् सर्वं। तो अहम् उक्तवान् लयं यदि वर्तते भवतां पार्श्वे तर्हि तु अहं किमपि वक्तुम् इच्छामि। लयं नास्ति चेत् तु केवलं भावं वदामि। लयम् आगच्छेत्, तस्मिन् लये भवान् किमपि रचयतु। तो बहु सुन्दरम् अनेन रचितमस्ति। इदानीं भवद्भिः तत्र इदानीं भवत्याः मुखात् श्रुत्वा बहु आनन्दं तत्र अनुभवामि। तीव शोभनं, बहु सुन्दरं। प्रार्थ्यतां महोदय। इयं प्रतियोगिता मुस्कान किमपि वक्तुं? हाँ, मुस्कान वर्तते। मुस्कान। आमां मुस्कान। आं महोदय, अहं सर्वेभ्यः नमो नमः। मम नाम मुस्कान कुमारी अस्ति। अहम् इदानीम् एकं शिबिरगीतं गायितुम् इच्छामि। पठत संस्कृतं वदत संस्कृतं पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयं ज्ञानवैभवं वेदवाङ्मयं लसत यत्र भवभयापहार मुनिविराजितं लसत यत्र भवभयापहार मुनिविराजितं कीर्तिराजिता यस्य परिणयात्
कीर्तिराजिता यस्य परिणयात् व्यास भास कालिदास बान मुख्य कविभिः व्यास भास कालिदास बान मुख्य कविभिः पठत संस्कृतं वदत संस्कृतं स्थानमुर्जितं यस्य मनवते वाग्विचिन्तका हि वाक्षुरस्य वीक्ष मधुरताम् वाग्विचिन्तका हि वाक्षुरस्य वीक्ष मधुरताम् यद्विना जना नैव जानीते यद्विना जना नैव जानीते भारतीय संस्कृतिं सनातना विदाम्बराम् भारतीय संस्कृतिं सनातना विदाम्बराम् पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि जयतु संस्कृतं संस्कृतिस्तथा जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च प्रेरणा च मनुकुलम् संस्कृतस्य संस्कृतेश्च प्रेरणा च मनुकुलम् जयतु संस्कृतं जयतु मनुकुलम् जयतु संस्कृतं जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम् जयतु जयतु संस्कृतं जयतु जयतु मनुकुलम् पठत संस्कृतं वदत संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि। धन्यवाद। गौरव महोदय, आं महोदय। अत्र अंशुकुमारी वर्तते, सापि किमपि गायति। अंशुकुमारी अंशुकुमारी सभी शिक्षकों को मेरा नमो नमः। एक गीत है जो मैं प्रस्तुत करना चाहूंगी। कालिदासो जने जने कंठे कंठे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् ग्रामे ग्रामे नगरे नगरे ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् सरला भाषा मधुरा भाषा दिव्य भाषा संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् मुनिजनवाणी कविजनवाणी प्रियजनवाणी संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् वसतो वसतो रामचन्द्रितम् प्रियजन भाषा संस्कृतम् प्रियजन भाषा संस्कृतम् स्थाने स्थाने भारत देशे सदने सदने संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् मुनिजनवाच्य कविजनवाञ्छा प्रियजनवाञ्छा संस्कृतम् वदने वदने कार्यक्षेत्र वार्तालापे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् ग्रामे ग्रामे नगरे नगरे गेहे गेहे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम् कालिदासो जने जने कंठे कंठे संस्कृतम्। धन्यवाद। बहुशोभनं बहुशोभनम्। अत्र बहुशोभनं गीतम्। अग्रे इतोपि एका
इतोपि एका बालिका वर्तते, वयं विस्मरामः। भवान् जानाति तस्याः नाम किमस्ति? चिन्तयतु। का अस्ति महोदय? चिन्तयतु एकवारं। का न गीतवती, या प्रतिदिनं कक्षायाम् आगच्छति? मनीष महोदय, भवान् चिन्तयतु। गुञ्जन मेहता वर्तते। गुञ्जन मेहता वर्तते। आमां गुञ्जन। कुत्र लुक्कायिता अस्ति, कुत्रचित् लुक्कायिता अस्ति सा। नहीं, लुक्कायिता नास्ति, गुञ्जन। आम् आं महोदय। हाँ, आरभ्यताम्। ओ अस्ति अस्ति। मम नाम गुञ्जन मेहता अस्ति। अहम् एकं संस्कृतगीतं गातुम् इच्छामि। अवनितलं पुनरवतीर्णास्यात् संस्कृत गंगाधारा, धीर भगीरथ वंशोष्माकं वयमतु कृत निर्धारा, वयमतु कृत निर्धारा। अवनितलं पुनरवतीर्णास्यात् संस्कृत गंगाधारा, धीर भगीरथ वंशोष्माकं वयमतु कृत निर्धारा, वयमतु कृत निर्धारा। निपततो पंडित हर शिरसि प्रवहतु नित्यं नित्यमिदं वचसि, निपततो पंडित हर शिरसि प्रवहतु नित्यमिदं वचसि, प्रविशतु वैयाकरणमुखं पुनरपि वहता च मनसि, धीर भगीरथ वंशोष्माकं वयमतु कृत निर्धारा, वयमतु कृत निर्धारा। ग्रामं ग्रामं गच्छामः संस्कृत शिक्षां यच्छामः, ग्रामं ग्रामं गच्छामः संस्कृत शिक्षां यच्छामः, कृते प्रयन्ते किं न लभेत एवं सन्ति विचारा, एवं सन्ति विचारा। धीर भगीरथ वंशोष्माकं वयमतु कृत निर्धारा, वयमतु कृत निर्धारा। या माता संस्कृति मूला यस्या व्यापितशु विशाला, या माता संस्कृति मूला यस्या व्यापितशु विशाला, वाङ्गिरूपाशा भवतु लसतु चिरं सा वाङ्माला, लसतु चिरं सा वाङ्माला। यथा शुर्वाणी जनवाणी कर्तुं यथा महे कृते शूरा, यथा महे कृते शूरा। धीर भगीरथ वंशोष्माकं वयमतु कृत निर्धारा, वयमतु कृत निर्धारा। अवनितलं पुनरवतीर्णास्यात् संस्कृत गंगाधारा, धीर भगीरथ वंशोष्माकं वयमतु कृत निर्धारा, वयमतु कृत निर्धारा, वयमतु कृत निर्धारा। जयतु संस्कृतं, जयतु भारतम्। बहु शोभनम्। अग्रे वयं चलामः। समयः तु बहु जातः वर्तते महोदयः, तथापि इयम् अस्ति प्रतियोगिता। अहं चिन्तयामि यत् एकं गीतम् अञ्जल्याः भवतु, इतोपि एकं गीतं सीएल मिश्रायाः भवतु, तदनन्तरं वयं समापयामः। किम्? हाँ, सम्यक् अस्ति। प्रवीणः किमपि श्रावयितुम् इच्छति किं? प्रवीणोऽपि वर्तते। यदि सः किमपि इच्छति। न वदति। आं महोदय, एकं गोविन्द भजनं श्रावयामि। हाँ, श्रावयतु। भज गोविन्दं गोविन्दं भज मूढमते, दिनमपि रजनी सायं प्रातः, शिशिरवसन्तः पुनरायातः, कालः क्रीडति गच्छत्यायुः, तदपि न मुञ्चत्यासावायुः। भज गोविन्दं गोविन्दं भज मूढमते, यावद्वित्तोः पार्जनसक्तः, तावत् निज परिवारो रक्तः, पश्चाद्धावति जर देहे, वार्तां पृच्छति
कोऽपि न गेः भज गोविन्दं भज गोविन्दं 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 भज मूढमते पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुष्पारे कृपया पारे पाहि मुरारे भज गोविन्दं गोविन्दं भज मूढमते गेयं गीता नाम सहस्रं देयं श्रीपतिरूपमजस्रं नेयं सज्जन संगे चित्तं देयं जनाय च वित्तं भज गोविन्दं गोविन्दं भज मूढमते। शोभनम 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 बहु शोभनम। बहु सम्यक। सविता मिश्रा बहन है क्या? महोदय हम सीजल। अरे सविता सृजल, अरे मैं सविता, हमारी एक बहन है सविता मिश्रा, मैं उनको ढूंढ रहा था। मेरी मम्मी का तस्मिन् समये तुम आव। ओह तस्मिन् समये भवान्। तस्मिन् समये तुम। अस्तु अस्तु। तस्याः मातुः नाम वर्तते। हाँ सम्यक् सम्यक्। अस्तु तर्हि समयः तु बहु जातः वर्तते। इतोपि कोऽपि अवशिष्टः अस्ति किं महोदय? नहीं न केचन तत्र अवशिष्टाः सन्ति। तर्हि एतद्वयं भवतु अनन्तरं विरमामः। हाँ हाँ महोदय अहमेकं गीतं महोदय आमां गीतम् एकं गीतं भवत् उच्यते, एकम् अञ्जल्याः। अञ्जली भगिनी अस्ति न वा? अस्ति। किं गीतद्वयं भवतु अनन्तरं विरमामः महोदय? किं मनीष महोदय आदि सन्ति तर्हि? हाँ सेजल गीयताम्। रे प्रिया मधुर चंद्रिकायां मिले बनिरसस्थले प्रमोदते मना। रे प्रिया मधुर चंद्रिकायां मिले बनिरसस्थले प्रमोदते मना। आजा सनम मधुर चांदनी में हम तुम मिले तो वीराने में भी आ जाएगी बहार। आजा सनम मधुर चांदनी में हम तुम मिले तो वीराने में भी आ जाएगी बहार। दोलायते मुदाम्बरम दोलायते मुदाम्बरम आख्याति मन मनस चंचलायते मम प्रियतम हे चल प्रिय तारक निवास। आख्याति मम मनस चंचलायते मम प्रियतम हे चल प्रिय तारक निवास। कहता है दिल और चलता है दिल मेरे साजन तो ले चल मुझे तारों के पार। कहता है दिल और मचलता है दिल मेरे साजन तो ले चल मुझे तारों के पार। आख्याति मन मनस चंचलायते मम प्रियतम हे चल प्रिय तारक निवास। रमते नहीं मेरे मानसम रमते नहीं मेरे मानसम रे प्रिया मधुर चंद्रिकायां मिले वनिरतस्थले प्रमोदते मना। बहुत सुंदर। वाह वाह सृजल वाह। बहु शोभनं बहु शोभनं। मधुरं स्वरम्। अस्माकं महोदयः मनीष महोदयः अपि गायन्तः आसन्। हाँ इदं गीतं बहु अस्ति प्रतीयते। नहीं समय तो हो जाता अग्रे समयः कुत्र जातः? समयः अत्रैव वर्तते। भवान् एव समयः। भवान् एकं गीतं श्रावयिष्यति। अस्तु महोदय एकं गीतं अहमपि श्रावयामि। यतोहि तत्र ये छात्राः उपस्थिताः सन्ति तेषां स्वराः स्वराणि वा बहु समीचीनानि सन्ति।
तथापि अहमपि एकं सरस्वतीं गीतं श्रावयितुम् इच्छामि। श्रावयन्तु। निनादय महोदय। निनादय नवीना मये वाणि वीणाम् मृदुङ्गाय गीतिं ललितनीतिलीनाम्। निनादय नवीना मये वाणि वीणाम् मृदुङ्गाय गीतिं ललितनीतिलीनाम्। मधुरमञ्जरी पिञ्जरी भूतमाला लसन्ते वसन्ते लसन्तीह सरसा रसाला। कलापाललित कोकिला काकलीनाम् निनादय नवीना मये वाणि वीणाम्। वहति मंद मंदम सनीरे समीरे कलिंदात्मजाया सवानीरतीरे। नतां पंक्तिमालोक्य मधुमाधवीनां निनादय नवीना मये वाणि वीणाम्। निनादय नवीना मये वाणि वीणाम्। धन्यवादः। भवतु ध्वनिः इतोपि मधुरः वर्तते महोदय। बहु सम्यक् गायन्ति मनीष महोदय। वयं तु जानीमः एव न स्मः। एवं नास्ति, मम ध्वनि तादृशः नास्ति यथा अस्माकं छात्राणां वर्तते। इति तु मम मनं तोषयितुं भवन्तः वदन्ति इति अहं जाने। अस्तु, तथापि उत्साहवर्धनं यदि भवद्भिः कृतः मम, तर्हि अहं गौरवान्वितो भवामि। शोभनं शोभनं। तथा नास्ति। अस्तु महोदय, अग्रे चलामः। अग्रे अञ्जलि भगिन्याः एकं गीतं भवतु, अनन्तरं विरमामः। अंजलि भगिनी अस्ति, शीघ्रम्। अस्तु महोदय। अहं सूरावयं धीरावयं गीतं गायामि। सूरावयं सूरावयं धीरावयं वीरावयं सुतराम। गुणशालिनो बलशालिनो जयगामिनो नितराम। सूरावयं धीरावयं वीरावयं सुतराम। गुणशालिनो बलशालिनो जयगामिनो नितराम। दृढमानसा गतलालसा प्रिय साहसा सततं जनसेवका अति भावुका शुभ चिंतकारियतम। धन कामना सुख वासना न च वंचना हृदय पुरजस्वला वरचस्वला अति निश्चला विजये। गत भीतयो धृत नीतयो दृढ़ साक्तयो निखिला यामो वयं
समराङ्गणं विजयार्थिनो वाला। जगदीश है परमेश है सकलेश है भगवन। जय मंगलम परमोज्वलम नो देहि परमात्मन्। सुरावयं वीरावयं सुतराम। गुणशालिनो बलशालिनो जयगामिनो नितराम। जयगामिनो नितराम। धन्यवाद महोदय। बहु शोभनम्। अग्रे वयं चलामः। यतोहि छात्राः विद्यार्थिनः अपि पलायन्तः सन्ति, अत एव अस्माकम् अत्र उपस्थिताः सन्ति अस्माकम् अग्रजाः डॉक्टर रामसेवक मिश्र महोदयाः। ये निर्णायकरूपेण डॉक्टर रामसेवक महोदयाः इतोपि अस्माकम् अग्रजाः डॉक्टर मनीष चंद्र पाण्डेय महाभागाः। एतौ महाभागाः निर्णायकरूपेण आसताम्। तर्हि रामसेवक महोदयम् अहं निवेदयामि यत् अस्माकं किञ्चित् स्ववचांसि अत्र अनुगृह्णन्तु। अत्र वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अत्र उपस्थिताः मनीष महोदयाः, गौरव महोदयाः एवं अस्माकं प्रतिभागिनः सर्वे छात्राः। अत्र अद्य महान् आनन्दस्य विषयः यत् कविसम्मेलनं तु जातमेव, तथापि अत्र बह्व्यः अत्र प्रतिभाः सन्ति यासां वयं न जानीमः, येषां वयं न जानीमः, किन्तु अत्र पटले सर्वासां च प्रतिभा अत्र दृश्यते। सर्वेषां छात्राणां पार्श्वे किमपि अस्ति, काचित् प्रतिभा निगूढा वर्तते। तां प्रतिभां तत्र बहिः आनयन्तु। स्वां प्रतिभां, निगूढां प्रतिभां बहिः आनयितुम् एतत् मञ्च वर्तते, इदं मञ्चं वर्तते। तर्हि अत्र बहु शोभनरीत्या एते प्रस्तुतवन्तः स्वस्य गीतं, स्तोत्रं, काव्यं। सर्वे तत्र विजेताराः सन्ति, एते विजेताराः सन्ति सर्वे एव। बहु सुन्दररीत्या एते सर्वे गीतवन्तः। अस्माकं गुरुमहोदयाः अपि प्रसन्नाः अभवन्। एतत् एव आनन्दस्य विषयः यत् पंकज झा महोदयाः अतीव आनन्देन अत्र गतवन्तः एतान् श्रुत्वा। अतः कः प्रथमः, कः द्वितीयः, कः तृतीयः, सर्वे एव प्रथमः। सर्वे जे अत्र प्रतिभागं कृतवन्तः, जे न कृतवन्तः, सर्वे तत्र प्रथमस्थानीयाः एव सन्ति। तथापि एतेषां कृते किमपि श्वः समूहे वयं वदामः किं भविष्यति, एतेषां विषये किं भवतु। अद्य एवमेव रात्रिशयनं भवतु यद् अहं प्रथमा, अहं द्वितीया, अहं तृतीया, अहं का
श्वः वदिष्यामि, रात्रिम् एवमेव गच्छतु, रात्रि एवमेव गच्छतु। किं गौरवमहोदयः? एतत् एव उक्त्वा अहं महोदय श्वः भवति। हा, श्वः वदिष्यामि। श्वः भविष्यति। प्रेषयिष्यामः यत् कः प्रथमः का वा श्वः वदिष्यामः। हा, श्वः करिष्यामः अपि कक्षायां वदिष्यामः। निश्चयेन तेषां सर्वासां संस्कृतिः तु शोभना वर्तते एव, तथापि एतेषां अस्ति एव। जी, एकः अस्माकं ज्येष्ठाः मनीष महोदयः अपि निर्णायकरूपेण आसन्। महोदयाः किमपि वदन्तु अस्मिन् विषये। धन्यवादः गौरव महोदयः। आशा सुरासी भवदङ्गवल्ली भासैव दासी कृतदुग्धसिन्धुं मन्दस्मितैर्निन्दितसारदिन्दुं वन्दे रविन्दासन सुन्दरी त्वां, वन्दे रविन्दासन सुन्दरी त्वाम्। अस्यां प्रतियोगितायां काव्यगोष्ठौ वा ये छात्राः उपस्थिताः सन्ति, तथा च अत्र मुख्य अतिथितत्त्वेन प्राप्ताः झा गुरुमहोदयाः, मम मित्रं रामसेवक गुरुमहोदयाः, तथा च अस्य कार्यक्रमस्य सञ्चालकरूपेण प्राप्ताः गौरवमहोदयाः सन्ति। एतेषां सर्वेषां श्रमेषां वा स्वागतं वर्तते, अभिनन्दनं वर्तते। यथा पूर्वं मम मित्रं रामसेवक महोदयः उक्तवान् यत् सर्वे एव उपस्थिताः छात्राः प्रथम स्थानीयाः वर्तन्ते। तो भवन्तः सर्वे छात्राः विधां कुर्वन्तु, जानन्तु इयं कक्षा, इयं प्रतियोगिता वा इयं गोष्ठी भवतां कृते एव वर्तते। अस्यां कक्षायाम्, अस्यां गोष्ठौ वा ये छात्राः समागताः सन्ति ते सर्वे अभिनन्दनीयाः सन्ति। कथं? पूर्वं तु जानन्तु कि यत् अस्यां भवताम् उपस्थितिः एव भवतां मनसि यः दृढः विश्वासः वर्तते, अहं संस्कृतं वक्तुं समर्थाः भविष्यामि इति विश्वासः एव भवतीनां च उन्नतिशिखरे भवतीः च उन्नतिशिखरे आरोहिष्यत्। अत्र एकः श्लोकः वर्तते, अमन्त्रमक्षरं नास्ति, नास्ति मूलमनौषधम्, अयोग्यः पुरुषः नास्ति, योजकस्तत्र दुर्लभः। अत्र सर्वेषां छात्राणाम् एकस्थाने या उपस्थितिः वर्तते, तेषां छात्राणाम् उपस्थितौ योजकत्वेन मम मित्रं रामसेवक महोदयस्य महान् कर्तव्यं, महान् कर्म वर्तते इति वयं मन्ये, इति अहं मन्ये। नहीं अस्ति महोदय। तथा च छात्राः अपि इदं जानन्तु यत् अत्र ये केचन छात्राः संस्कृतं गीतं श्रावितवन्तः, तेषां गीतं बहु सुमधुरम् आसीत्। यदि मनसि एकः विचारः, द्वौ वा त्रयः वा विचाराः आगच्छन्ति वारं यत् अहं संस्कृतं न वक्तुं समर्था भवामि वा अहं कदा संस्कृतं वक्तुं समर्था भविष्यामि, तु जानन्तु इदम् अत्र कश्चन अपि जन्तु एतादृशः न वर्तते येषां पार्श्वे कश्चन गुणः
न भवेत्। सर्वे गुणज्ञाः एव वर्तन्ते। यतो पश्यन्तु अत्र विचित्रे खलु संसारे नास्ति किंचित् निरर्थकम् अश्वश्चेद्धावने वीरः हारस्य वहने खरः। अर्थात अयं संसारः विचित्रः वर्तते। विचित्रे अस्मिन् संसारे सर्वे एव स्व स्व गुणेषु दक्षाः वर्तन्ते। यः अश्वः भवति सः धावने वीरः अस्ति। सः बहु शीघ्रं धावति। परन्तु तत्रैव तस्मिन् जातौ एव उपस्थितः यः खरः वर्तते, यः गर्दभः वर्तते, सः तु धावने वीरः नास्ति, परन्तु भारस्य वहने सः वीरः वर्तते। यावन्तं भारं सः वोढुं शक्तः अस्ति, तावन्तं भारं न कश्चन शक्तः भवति जन्तुः। अतएव इमानि सर्वाणि सुविचाराणि जीवने धृत्वा सर्वे अहमैकयाः अस्यां कक्षायाम् अस्यां गोष्ठौ आगच्छन्तु, परस्परं प्रोत्साहयतु, तथा च संस्कृतम् अवगच्छन्तु, प्रचारं प्रसारम् अपि कुर्वन्तु। इदम् एव अस्माकं महान् कर्तव्यं वर्तते। तथा च संस्कृतं यदि भवत्यश्च यदि पठिष्यन्ति, निश्चितं इयं संस्कृत भाषा अस्माकं जीवनम् अग्रे सारयति, अग्रे नयति इति, अग्रे नेष्यति वा इति मम विश्वासः वर्तते। इमानि वचांसि उक्त्वा एव अहं विरमामि। धन्यवादः। धन्यवादः महोदय। अत्र अहं मन्ये अत्र सर्वे बहु सम्यक् रीत्या एव गीतवन्तः सन्ति। ये निर्णायकरूपेण अस्माकं ज्येष्ठाः अग्रजाः ये आसन्, अहं मन्ये तेषामपि गीतानि स्तब्धा अभविष्यत् निर्णयसमये इति अहं मन्ये। यत् कस्मै कियान् अङ्कः देयः इति। अस्तु, निश्चितम् इयं समस्या तु अस्माकं पुरतः वर्तते। कः श्रेष्ठः, कः प्रथमः, कः द्वितीयः, कः तृतीयः वा, तथापि सर्वे श्रेष्ठाः अत्र वर्तन्ते। अस्तु अस्तु गौरवजी। अत्र गौरव महोदय अत्र सञ्चालकत्वेन वर्तते। तर्हि अस्माकं कर्तव्यं वर्तते गौरव महोदयेन अपि एकं गीतं गूयेत। अतः अहं सञ्चालकं गौरव महोदयं निवेदयामि, ते आगत्य एकं सुमधुरं गीतं गायन्तु, अस्माकं च प्रोत्साहयन्तु। अनन्तरं कुलगीतं भविष्यति। गौरव महोदयस्य गीतस्य अनन्तरं समयः तु जातः अस्ति, तथापि अस्माकं ज्येष्ठानां यदि आज्ञा वर्तते तर्हि निश्चयेन पङ्क्तिद्वयमपि भवतु। गायामि एव यथा अस्ति। ग्रामे नगरे समस्तराष्ट्रे, ग्रामे नगरे समस्तराष्ट्रे, रचैम संस्कृतभवनम्, रचैम संस्कृतभवनम्। कथं? तर्हि इष्टिकां विना मृत्तिकां विना, इष्टिकां विना मृत्तिकां विना, केवल संभाषण विधया, संस्कृत संभाषण कलया, ग्रामे नगरे समस्त राष्ट्रे, रचैम संस्कृत भवनम्, रचैम संस्कृत भवनम्। धन्यवादः। कुलगीतं
साधना गास्यति कुलगीतं। मनीष महोदय किमपि वदति? न वदामि, शीघ्रं चलतु कुलगीतानि। हा, साधना वर्तते, साधना। आं महोदय। भारतीयैकता साधकं संस्कृतं, भारतीयत्वसम्पादकं संस्कृतं, भारतीयैकता साधकं संस्कृतं, भारतीयत्वसम्पादकं संस्कृतम्। ज्ञानपुञ्जप्रभादर्शकं संस्कृतं, सर्वदानन्दसन्दोहदं संस्कृतं, भारतीयैकता साधकं संस्कृतं, भारतीयत्वसम्पादकं संस्कृतम्। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा, ज्ञान जला गतिसारा, छल छल कल कल प्रवहतु दिश दिशि, पावन संस्कृत धारा, पावन संस्कृत धारा, पावन संस्कृत धारा। अमरवाणी विजयताम्। अमरवाणी विजयताम्। जयतु संस्कृतं, जयतु भारतम्। जयतु संस्कृतं, जयतु भारतम्। अत्र समागतेभ्यः सर्वेभ्यः अपि धन्यवादं विदधामि। सर्वे प्रतिभागिनः तेभ्यः धन्यवादं विदधामि। अस्तु, पुनर्मिलामः। शुभरात्रिः। शुभरात्रि। नमो नमः। नमो नमः महोदय, पुनर्मिलामः।